वेल्कम टू ईपीजी पाठशाला। भवद्भ्यः सर्वेभ्यः स्वागतं व्याहरामि। अहं विष्णुनम्बूतिरिः। पञ्चमं पत्रं भवति लघुशब्देन्दुशेखरः, तत्र सन्धिपञ्चकम्। अद्यतनपाठः लोपशाकल्यस्य एकः पूर्वपरयोः। अद्यतने पाठे मुख्यांशाः लोपशाकल्यस्य इत्यत्र भो भगो अघो इत्येतेषां सम्बन्धः कुतो नास्ति। सूत्रवृत्तौ पदान्तयोः इति कथं लब्धम्। अवर्णपूर्वयोः पदान्तयोः इति दलोपादाने किं प्रयोजनम्। अशि इति किमर्थम्। अशि इत्यनर्थकमिति सिद्धान्तः। एकः पूर्वपरयोः इति सूत्रे एकग्रहणं विनापि एकादेशत्वं कथम् इत्यादयः अन्येपि केचन विषयाः अस्मिन् पाठे मुख्यतया भवन्ति। एचोयवायावः वान्तोयि प्रत्यये धातोस्तन्निमित्तस्यैव क्षय्यजय्यौ शक्यार्थे क्रय्यस्तदर्थे भय्यप्रवय्ये च छन्दसि इति षट् सूत्राणि। तथा गोर्यूतौ छन्दस्य उपसंख्यानम् अध्वपरिमाणे च इति द्वे वार्तिके च अयवायावादेशविधायकानि सन्ति। पूर्वस्मिन् पाठ्यांशे एचोयवायावः वान्तोयि प्रत्यये धातोस्तन्निमित्तस्यैव इति सूत्रत्रयं, गोर्यूतौ छन्दस्य उपसंख्यानम् अध्वपरिमाणे च इति वार्तिकद्वयं च पठितम्। अयाद्यादेशाः यदा पदान्ताः सम्भवन्ति तदा लोपशाकल्यस्य इति त्रैपादिकेन सूत्रेण लोपः प्रवर्तते। तस्मात् तत्सूत्रमिह विचार्यते लोपशाकल्यस्य इति। रोस्सुपि भो भगो अघो अपूर्वस्य योषि व्योर्लघुप्रयत्नतरशाकटायनस्य लोपशाकल्यस्य ओतो गार्ग्यस्य इति सूत्रक्रमः। भो भगो अघो अपूर्वस्य अशि व्योः इति त्रीणि पदानि अनुवर्तन्ते लोपशाकल्यस्य इत्यत्र। रोः इति पदं तु नानुवर्तते। कुतः? स तस्मा आचष्टे, सः तस्मै आचष्टे इत्यत्र सन्धौ कृते स तस्मा आचष्टे इत्यादि भाष्यप्रयोगदर्शनात् रोः इत्यस्य अनुवृत्तिः नास्ति इति अस्माभिरनुमीयते। भो भगो अघो इत्येतद्विषये अनेन विहितं वैकल्पिकलोपं बाधित्वा नित्यमेव लोपः विधीयते ओतो गार्ग्यस्य इति सूत्रेण। तथा च अपूर्वस्य इत्येव प्रकृतसूत्रे सम्बध्यते। अशिपरे अवर्णपूर्वयोः पदान्तयोः वकारयकारयोः विकल्पेन लोपस्यात् इति सूत्रार्थः। उदाहरणं हरे एहि। अत्र एचोयवायावः इति सूत्रेण अयादेशे हरय् एहि, अत्र यकारस्य लोपशाकल्यस्य इति सूत्रेण लोपे हर एहि। तथा विष्णो एहि इति स्थिते एचोयवायावः इत्यनेन अवादेशे विष्णव एहि इत्यत्र लोपशाकल्यस्य इति वकारलोपे विष्ण एहि इत्यपि भवति। एतत् सूत्रविषयकाः केचन विचाराः शेखरे विद्यन्ते, तान् पश्यामः। तत्र प्रथमम् अवर्णपूर्वयोः इति पदं किमर्थम् इति दलप्रयोजनं विचारितम्। अवर्णपूर्वयोः इत्यस्य अभावे गौरी अत्र इति स्थिते शुद्ध्युपास्यः इति सूत्रेण ईकारस्य यणादेशे गौर्यत्र इत्यादौ गौर्यत्र गौर्य अत्र इत्यादौ रेफपूर्वकः यकारः न तु अवर्णपूर्वः, तादृशस्थले लोपः माभूत् इति कृत्वा अत्र अवर्णपूर्वयोः इत्युपात्तम्। अनन्तरं पदान्तयोः इति किम्? अवर्णपूर्वयोः पदान्तयोः यवयोः, यवयोः पदान्तत्व अभावे को दोषः इति।
पदस्य इत्यधिकृतम् अत्र अवर्णपूर्वयोः व्योः इति तस्य विशेषणं तदन्तविधिना अवर्णपूर्वौ यौ वकार यकारौ अवर्णपूर्वयोः इत्यस्य व्योः इत्यत्र विशेषणत्वम् अवर्णपूर्वौ यौ वकार यकारौ तदन्तस्य पदस्य इत्येवं व्योः इत्यस्य पदस्य इत्यत्र विशेषणत्वं तथा च तदन्तविधिः एवञ्च अवर्णपूर्वौ यौ वकार यकारौ तदन्तस्य पदस्य अवर्णपूर्ववकार अन्तपदस्य अवर्णपूर्वयकारान्तपदस्य लोपः इत्यर्थः तत्र स लोपः अलोन्त्यस्य इत्यनेन अन्त्यस्य भवति कौमुद्यां तु फलितार्थः उच्यते पदान्तयोः यवयोः इति तदभावे एवञ्च तत्र पदस्य इत्यधिकार अभावे यकारवकारयोः पदान्तत्व अभावस्थले अयं लोपः मा भूत् तदभावे हरये इत्यादौ यथा हरे एहि इति स्थिते हरयु एहि इत्यत्र हरयु इति पदं भवति यकारः पदान्तो भवति एवमत्रापि हरये इत्यत्र हरे ङे इत्यवस्थायां एकारस्य यजोयवायावः इति सूत्रेणैव अयादेशे हरयु ए इति स्थिते हरयु इत्यस्य पदत्वाभावात् यकारस्य पदान्तत्वाभावात् लोपः नेष्यते सूत्रवृत्तौ पदान्तयोः इत्यस्य अभावे अत्रापि लोपः प्रसज्येत इदानीम् अशि इति पदं किमर्थम् इति विचारः अशि इत्युक्ते के वर्णाः अयुण् इत्यारभ्य जबगडदशि पर्यन्तं तदनन्तरं खफ चठथ चटतव् कपयि शशसरि हलु इत्यस्ति परन्तु पूर्वत्रापि हकारो वर्तते इति कृत्वा ख फ छठथ चटत कप शशस एतेषु परेषु यवयोः लोपो माभूत् अशि ततः पूर्वतनेषु अकारादारभ्य जबगडदशि तावत्पर्यन्तं विद्यमानेषु वर्णेषु परेष्वेव लोपः इष्यते ख फ इत्यादिषु परेषु लोपो मा भूत् इति कृत्वा अशि इत्युपात्तं सूत्रे एतेषु परेषु पदान्तयोः यकारवकारयोः अत्यन्तं विरलः सम्भवः यतः यदा यकारः पदान्तो भवति वकारो वा पदान्तो भवति ततः परं ख फ इत्यादि वर्णैः आरभमाणं पदम् अत्यन्तं विरलं यथा वृक्षं वेति इत्यर्थे वृक्षशब्दे उपपदे वी धातोः क्वीपि वृक्षवी शब्दः वृक्षव्यम् आचष्टे इत्यर्थे वृक्षवी शब्दात् प्रातिपदिकात् धात्वर्थे बहुलमिष्ठवच्च इति गणसूत्रेण णिच् ततः अन्येभ्योऽपि दृश्यन्ते इति सूत्रेण विच् इष्ठवद्भावेन टिलोपे नेरनिटि इति सूत्रेण णिलोपे विचः सर्वलोपे च वृक्षव् इति प्रातिपदिकं निष्पद्यते ततः प्रथमैकवचने वृक्षव् सु इति स्थिते सुलोपे वृक्षव् इति पदं सिद्ध्यति इदानीं वृक्षव् करोति इत्यादि वाक्ये ककारे परे वलोपः न भविष्यति अशि परे इत्युक्तत्वात् इति प्रत्युदाहरणं वक्तव्यम् अशि इति किमर्थम् अशि इत्यस्य अभावे वृक्षव् करोति इत्यादि स्थले पदान्तस्य वकारस्य लोपो माभूत् इति वक्तव्यम् अत्र प्रश्नः इष्ठवद्भावेन टिलोपे नेरनिटि इति णिलोपे च वृक्षव् विच् इत्यवस्थायां वकारस्य वकारे परे लोपो व्योर्वलि इति सूत्रेण लोपः प्राप्नोति खलु कथं वृक्षव् इति रूपमेव कथं सिद्ध्यति इति अत्र इदमुत्तरं वृक्षवी णिच् विच् इत्यत्र टिलोपनिलोपयोः अचः परस्मिन् पूर्वविधौ इति स्थानिवद्भावेन वकारपरकत्व अभावात् वकारस्य लोपो न भविष्यति
तत्र टिलोपे कृते निलोपे च कृते अचः परस्मिन् पूर्वविधौ इति सूत्रेण तत्र निलोपस्य स्थानिवद्भावः भवति चेत् तत्र वकारपरकत्वं न भवति इति कृत्वा लोपो न भविष्यति इति समाधानं वर्तते। अत्र पुनः प्रश्नः, अचः परस्मिन् पूर्वविधौ इति स्थानिवद्भावस्य न पदान्तद्दुर्वचनवरेयलोपस्वरस इत्यादिना निषेधः उच्यते खलु। प्रकृते वृक्षव करोति इत्यत्र वकारः पदान्तः, पदान्तस्य विधौ कर्तव्ये स्थानिवद्भावः निषिध्यते। तथा च विचः वकारनिमित्तीकृत्य वलोपः लोपो व्योर्वलि इति सूत्रेण वलोपः भवत्येव खलु इति। अत्र किम् उत्तरं, प्रातिपदिकात् णिच् क्रियते न तु सुबन्तात्। तथा च प्रातिपदिकात् धात्वर्थे बहुलमिष्ठवच्च इति प्रातिपदिकात् खलु णिच् क्रियते। तथा च वृक्षव विच् इत्यत्र वृक्षव इत्येतावतः समुदायस्य पदत्वं नास्ति। किञ्च न पदान्तसूत्रे पदान्तविधौ कर्तव्ये स्थानिवद्भावो नास्ति इत्यत्र पदचरमावयवे कर्तव्ये स्थानिवत्वं न इत्यर्थः। प्रकृते वलोपः न पदचरमावयवः, एवमपि समाधानं वक्तुं शक्यते। किञ्च अत्र निलोपटिलोपयोः स्थानिवत्वनिषेधेन टेः णेश्च अभावमाश्रित्य वकारस्य पदान्तत्वं वक्तव्यं। वकारस्य पदान्तत्वेन च स्थानिवत्वनिषेधो वक्तव्यः इत्यन्योन्याश्रयदोषः। पदान्तत्व अभावे स्थानिवत्वनिषेधोऽपि न सिद्ध्येत्, एवमपि द्रष्टुं शक्यते। अत्र पुनः प्रश्नः, वृक्षव करोति इत्यत्र वृक्षव इति समुदायस्य सुप्तिङन्तं पदमिति सूत्रेण पदसंज्ञायां सत्यामेव वकारस्य पदान्तत्वप्रयुक्तलोपप्राप्तिः, तद्वारणार्थम् अशिग्रहणञ्च। किन्तु पदसंज्ञायां कर्तव्यायां टिलोपस्य स्थानिवद्भावे सति ईकारस्यैव पदान्तत्वं न तु वकारस्य। तथा च पदान्तत्व अभावादेव लोप अप्राप्त्या तद्वारणार्थम् अशिग्रहणं व्यर्थं खलु इति। तत्र किमुत्तरं, पूर्वत्रासिद्धीयेन स्थानिवत् इति वार्तिकमस्ति। पूर्वत्रासिद्धीयस्य विधेः प्रवृत्त्यर्थं प्रतिबन्धार्थं वा स्थानिवत्वं नाश्रयणीयम् इति तेन वार्तिकेन उच्यते। प्रकृते लोपशाकल्यस्य इति सूत्रं पूर्वत्रासिद्धीयं भवति, तस्य प्रतिबन्धार्थं स्थानिवत्वं न आश्रयितुं शक्यते इति। वस्तुतः अशिग्रहणम् अनर्थकं सूत्रे इति सिद्धान्तः। कुतः उक्तम्, अशिग्रहण अभावे वृक्षव करोति इत्यादि स्थले अत्यन्तं विरलतया विद्यते पदान्ततया वकारो वा यकारो वा। तादृशस्थले दोषवारणार्थम् अशिग्रहणम् इति कथञ्चित् तत्र प्रत्युदाहरणं कल्पनीयं। परन्तु वृक्षव इत्यादेः अनभिधानम् इत्येव सिद्धान्तः। कुतः, तत्र प्रमाणं विद्यते। भाष्ये लण्सूत्रस्थभाष्ये न पदान्ताः हलः अणः सन्ति इति किञ्चित् वाक्यं विद्यते। पदान्ताः हलः अणः नाम हय वर ल इत्येते वर्णाः पदान्ततया न सन्ति इति तस्य भाष्यवाक्यस्य आशयः। अजिग्रहणम् अनर्थकम् अन्यत्राभावात् इति वार्तिकमपि अस्ति। भो भगो अघो अपूर्वस्य योषि इति सूत्रे अशिग्रहणम् अनर्थकम् अन्यत्र अभावात् इति वार्तिकमपि अस्ति। एवञ्च अशिग्रहणं सूत्रे अनर्थकम् इत्येव सिद्धान्तः इति द्रष्टुं शक्यते। इदानीम् एकः पूर्वपरयोः इति सूत्रम्। एकः पूर्वपरयोः इत्यधिकारसूत्रम्। अस्मिन् अधिकारे एकादेशसन्धिविधायकानि सर्वाणि सूत्राणि निविष्टानि। तत्र पूर्वपरयोः इति षष्ठीद्विवचनान्तं। षष्ठीस्थानयोगा इति परिभाषा अनुरोधेन पूर्वपरयोः स्थाने इत्यर्थः। आद्गुणः वृद्धिरेजि इत्यादि सूत्रेषु पूर्वपरयोः एकः इति पदद्वयम् अनुवर्तते। तथा च आद्गुणः इत्यादेः अवर्णात्
अचि पूर्वपरयोः एकः गुणः अवर्णात् एचि पूर्वपरयोः एको वृद्धिः इत्येवं तत्र तत्र एकादेशविधायकसूत्रेषु अर्थः वर्णनीयः। अत्र विचारः कृतः शेखरे एकग्रहणं किमर्थं पूर्वपरयोः स्थाने गुणः पूर्वपरयोः स्थाने वृद्धिः इत्येवं तत्र तत्र सूत्रार्थो लभ्यते। गुणः वृद्धिः इत्येवं विधेयसमर्पकपदेषु एकवचनं विवक्षितं। तथा च पूर्वः परः इति स्थानिद्वये सत्यपि एकवचनप्रयोगात् नाम पूर्वपरयोः स्थाने गुणः पूर्वपरयोः स्थाने वृद्धिः इति एकवचनप्रयोगात् एक एव गुणः आदेशो भवति, एका एव वृद्धिः आदेशो भवति। न हि एकः आदेशः उभयोरपि स्थाने पृथक् पृथक् भवितुमर्हति। पूर्वस्य स्थाने गुणः स्यात्, परस्य स्थाने गुणः स्यात् इत्येवं वाक्यभेदेन अन्वयः न क्रियते। किन्तु पूर्वपरयोः स्थाने गुणः इत्येव गुणः इत्यस्य पूर्वपरसमुदाये अन्वयः, पूर्वपरस्थाने गुणः स्यादित्येवम् एकमेव वाक्यं। यथा अनयोः पूरयोः कटं कुरु इत्युक्ते एकेन पूलेन एकः कटः क्रियते, अन्येन पूलेन अन्यः कटः क्रियते इति न। द्वाभ्यां पूलाभ्याम् एक एव कटः क्रियते, पूलद्वयसम्बन्धी एक एव कटः। एवञ्च प्रकृते तथैव पूर्वपरयोः गुणः इत्युक्ते पूर्वपरसमुदायस्थाने गुणः इत्युक्ते एक एव गुणः भवति इति अर्थात् सिद्ध्यति खलु इति प्रश्नः। अवर्णात् परस्य अचः अचः पूर्वस्य अवर्णस्य पूर्वपरयोः तयोः अवर्णाचोः स्थाने गुणः इत्येवं सूत्रार्थः। इदानीम् आद्गुणः इत्यत्र आद् इति पञ्चम्यन्तं भवति, तस्मादित्युत्तरस्य इति परिभाषानुसारेण अवर्णादुत्तरस्य इत्यर्थः। तथा च इको एणजीति सूत्रात् अजीति यदनुवर्तते तत्र तस्मादित्युत्तरस्य इति उत्तरस्य इत्येतद् विशेष्यत्वाय अचः इति षष्ठ्यन्तं क्रियते, अवर्णात् परस्य अचः इत्येवं। तथा अजि इति सप्तम्यन्तानुसारेण तस्मिन्निति निर्दिष्टे पूर्वस्य इति परिभाषा अनुसारेण अचः पूर्वस्य अवर्णस्य इति पूर्वत्रापि षष्ठ्यन्तं भवति। पूर्वपरयोः तयोः अवर्णाचोः स्थाने गुणः इत्येवं सूत्रार्थः तत्र तत्र सम्भवति। तथा च एकग्रहणं सूत्रे किमर्थम् इति प्रश्नः तिष्ठति। तत्र इदमेव उत्तरं। वस्तुतः एकग्रहणं विना अपि कार्यं सिद्ध्यति, तथापि एकग्रहणं स्पष्टप्रतिपत्त्यर्थम् इति सिद्धान्तः। उरण्यपरः इति सूत्रम्। कृष्ण ऋद्धि इत्यवस्थायाम् अकार ऋकारयोः आद्गुणः इति सूत्रेण एकादेशे गुणे प्रसक्ते, उरण्यपरः इति सूत्रेण प्रसंगावस्थायामेव अकारस्य रपरत्वं विधीयते। तथा च कृष्ण अरि धि कृष्णर्धि इति सिद्ध्यति। तत्र उरण्यपरः इति सूत्रं उपन्यस्तं कौमुद्याम् आद्गुणः इति सूत्रावसरे तदिदानीं व्याख्यायते। उरण्यपरः इत्यत्र उहु इति षष्ठ्यन्तं भवति। ऋ इत्यस्य षष्ठीस्थाने योग इति परिभाषानुसारेण उहु स्थाने इत्यर्थः सिद्ध्यति। यद्यपि विधौ परिभाषोपतिष्ठते नानुवादे इति न्यायेन एका परिभाषा अन्यस्यां परिभाषायां अनुवादे नोपतिष्ठते, तथापि तथा च अत्र उहु इत्यत्र अनुवादस्थले कथम् उस्थाने इति षष्ठीस्थाने योग इति परिभाषायाः प्रवृत्तिः इति जिज्ञासा चेत् पदोपस्थापकपरिभाषाविषये तद्वाक्यं विधौ परिभाषोपतिष्ठते नानुवादे इति। यथा
इको गुणवृद्धि अचश्च इत्येवं यया परिभाषया पदं विधिवाक्येषु उपस्थाप्यते तादृशस्थले विधो परिभाषोपतिष्ठते नानुवादे इति। उरण्यपर इति तु पदोपस्थापकपरिभाषा नास्ति इति कृत्वा षष्ठीस्थानयोगः इति परिभाषयैव अत्र व्यवस्था कर्तुं शक्यते। अन्याः परिभाषाः अनुवादेऽपि व्याप्रियन्ते। यथा अत्र तु प्रमाणम् उदात्तस्वरितयोर्यणः स्वरितोऽनुदात्तस्य इत्यादिस्थले उदात्तस्वरितयोः स्थाने यः यण् तस्य स्थाने इत्येवम् अनुवादभागेऽपि षष्ठीस्थानयोगः इति परिभाषा व्यापारिता विद्यते। इदानीम् उः स्थाने इति लब्धम्। स्थानेन्द्रतमः इति सूत्रात् स्थाने पदम् अन्यदनुवर्तते। तस्य च लक्षणया प्रसङ्गावस्थायाम् इत्यर्थः। स्थाने इति पदस्य प्रसङ्गावस्थायां प्रसङ्गे सति प्रसङ्गावस्थायाम् इत्यर्थः। उरण् इत्यत्र सूत्रे अण् इति प्रत्याहारः। स च प्रत्याहारः पूर्वेण नकारेण भवति न तु परेण। कथं ज्ञायते इति चेत् अप्तृन्तृच् इति सूत्रे प्रशास्तॄणाम् इति निर्देशो वर्तते। प्रशास्तॄणाम् इति कथं सिद्ध्यति? प्रशास्तृशब्दात् षष्ठी बहुवचने आं प्रत्यये ह्रस्वनद्यापो नुट् इति नुडागमे प्रशास्तृ नाम इत्यवस्थायां नामि इति सूत्रेण ह्रस्वस्य दीर्घे ऋवर्णे प्रशास्तृ इति भवति। इदानीम् अयं ऋवर्णः अण् भवति। यदि परेण नकारेण प्रत्याहारः तर्हि अयं ऋवर्णः अण् भवति। तर्हि तादृशम् अणं गृहीत्वा यदि उरण्यपरः इति सूत्रं व्याख्यायते परेण नकारेण यः प्रत्याहारः सिद्ध्यति तेन अण् प्रत्याहारेण यदि इदं सूत्रं व्याख्यायते तर्हि तत्रापि रबरत्वं कर्तव्यं। तथा च प्रशास्तॄर्णामिति स्यात्। परन्तु भगवता पाणिनिना प्रशास्तॄणामिति रबरत्वं विना निर्देशः कृतः। तेन ज्ञायते उरण्यपर इति सूत्रे अण् प्रत्याहारः पूर्वेण नकारेण न तु परेण इति। तथा च कः सूत्रार्थः इति चेत् उः प्रसङ्गे ऋवर्णस्य प्रसङ्गे प्रसङ्गावस्थायामेव अण् रबरः नाम ऋवर्णस्य स्थाने प्रसक्तः अण् प्रसङ्गावस्थायामेव रबरः भवति। रबरो भूत्वा तत्र स्थाने आदेशत्वेन आगच्छति इत्याशयः। इदानीं रबरः इत्यत्र कथं विग्रहः इति चेत् रः परो यस्य सः इति षष्ठ्यर्थबहुव्रीहिः। परशब्दः परावयववाचि। यस्य इति अवयवावयविभावे षष्ठी। परो यस्य सः रः परो यस्य सः इत्यत्र यस्य इति अवयवावयविभावे षष्ठी। तथा च यदागमास्तद्गुणीभूताः तद्ग्रहणेन गृह्यन्ते इति न्यायेन अര് आര് इര് ईര് उര് ऊര് इति समुदायानामेव आदेशत्वं न तु अकारस्य आदेशत्वं। रेफः तत्र परः भवति तस्मात् परतया रेफः भवति इति न। रेफरूप परावयवविशिष्टः यः समुदायः अര് इति तस्य समुदायस्य आदेशत्वम्। अत एव नाम परशब्दः अत्र परावयववाची स्वीक्रियते न तु दिग्वाचकः शब्दः अयम्। अत एव ऋकारस्य गुणवृद्धिः अरारावेव इति कश्चन नियमः व्याकरणनिकाये श्रूयते। सः नियमः उपपद्यते। अन्यत्रापि गुणो भवति वृद्धिर्भवति इति रेफशिरा गुणवृद्धिसंज्ञकः अभिनिर्वर्तते इति भाष्ये तत्र उच्यते। रेफशिराः गुणवृद्धिसंज्ञकः अभिनिर्वर्तते नाम अभिनिर्वृत्तेः प्रागेव
रेफशिराः एव गुणवृद्धिसंज्ञकः रेफविशिष्टस्य रेफशिरस्कस्य अणः नाम अकारस्य वा अकारस्य गुणसंज्ञा आकारस्य वृद्धिसंज्ञा इत्येव कैयटेनापि तत्र अयमर्थः उक्तः उहूस्थाने अण् प्रसज्यमान एव रपरो भवति पूर्वभक्तश्च रेफः इति अयं गुणः नाम पूर्वभक्तः नाम पूर्व अवयवः अयं गुणः इत्युक्ते रेफविशिष्टस्य गुणसंज्ञा इति अत्र प्रश्नः वर्णस्य वर्णान्तरं कथम् अवयवो भवितुमर्हति इदानीम् अरु आरु इत्यादि स्थले अकारस्य रेफः कथम् अवयवो भवितुमर्हति तथा हि हलन्ताच्च इति सूत्रे भाष्यवाक्यं विद्यते अयुक्तोऽयं निर्देशः कथं हि इको नाम हल् अन्तः स्यात् अन्यस्य अन्यः इति हलन्तः इक् इत्येवं कथं भवति नाम इकारस्य हल् कथम् अन्तो भवति अवयवो भवति तत्र समाधानम् इदं भवति भाष्ये अनेन विधीयमानो रेफः पूर्वस्य अन्तावयवो वा परस्य आद्यवयवो वा अभक्तो वा इति विचार्य पूर्वस्य अन्तावयवः इत्येव सिद्धान्तः कृतः यद्यपि वर्णस्य वर्णान्तरम् अवयवः वस्तुतः भवितुं नार्हति तथापि अनवयवे अवयवत्वं वचनेन आरोप्यते ततश्च अवयवसदृशः इति फलति तत्र परादित्वे वा अभक्तत्वे वा वव्रे इत्यादौ वृधातोः लीटि तप्रत्यये एषादेशे द्वित्वे वृ वृ ए इत्यवस्थायां उरत् इति सूत्रेण अभ्यास इर्वर्णस्य अकारादेशे उरन्रपरः इति रपरत्वे च वृ वृ ए इति स्थिते रेफस्य हलादिशेषः इत्यनेन लोपः न सिद्ध्येत् कुतः परादिः चेत् वृ वृ इति द्वितीयस्य वृ इत्यस्य आद्यवयवः अभक्तश्चेत् अभ्याससंज्ञा न भवति तस्मात् अभ्याससंज्ञकस्य एव अवयवः रेफः स्वीकर्तव्यः कुतः हलादिशेषः इत्यस्य अभ्यासस्य आदिः हले शिष्यते यः अभ्यासस्य आदिभिन्नः अवयवः तस्य लोपः इत्याशयः तथा च विरण्यपरः इति सूत्रेण लब्धस्य रेफस्य पूर्वान्तत्वं स्वीकर्तव्यमेव अत्र अन्यप्रश्नः परशब्दस्य दिग्वाचकत्वात् रः परः यस्मात् सः इति पञ्चम्यर्थबहुव्रीहिः खलु युक्तः इति अत्र समाधानं यदि पञ्चम्यर्थबहुव्रीहिपक्षः स्वीक्रियेत तर्हि अवयवत्वं न सम्भवति तथा सति को दोषः आद्गुणः वृद्धिरेचि इत्यादेः उरण्यपरः इति सूत्रेण एकवाक्यतया अवर्णात् अजिपरे रपरः गुणः एकादेशः स्यात् इत्येव अर्थः सम्पद्यते गुणः एकादेशः भवति तस्मात् परः रेफोऽपि भवति इत्येवम् अर्थः आयाति तत्र गुणसंज्ञा वा वृद्धिसंज्ञा वा अकारे आकारे चैव स्यात् न तु अरु आरु इति समुदाये गुणः आदेशः स्यात् इत्युक्ते अकारः आदेशः स्यात् रपरः स्यात् इत्युक्ते तस्मात् परः रेफः अपि स्यात् गुणसंज्ञा तु अकारे एव भवति वृद्धिसंज्ञा आकारे एव भवति तदा को दोषः इति चेत् पूर्वमेव उक्तं ऋकारस्य गुणवृद्धि अरारावेव इति कश्चन नियमः तत्र स्वीकृतः सः नोपपद्यते अणमनूद्य रपरत्वमनेन विधीयते इति केषाञ्चित् मतं विरण्यपरः इति सूत्रेण किं क्रियते इति चेत् अणमनूद्य येन केनचित् विधिसूत्रेण विहितम् अणम् अनूद्य रपरत्वमनेन विधीयते इति तत्र कैश्चित् व्याख्यातं सूत्रं तद् असाधु इति तत्र नागेशेन प्रतिपाद्यते
आद्गुणः इत्यादि सूत्रेण विहितस्य अणः अनेन सूत्रेण रवरत्वं क्रियते इति तत्र तेषाम् आशयः। परन्तु अकारस्तदानीमपि अयमेव दोषः, अकारस्यैव गुणसंज्ञा स्यात्, रेफविशिष्टसमुदायस्य गुणसंज्ञा ईष्यते ऋकारस्य गुणवृद्धि अरारावेव इत्यादि नियमानुसारेण। स च नियमः भाष्योक्तः भवति। तस्मात् तदेव प्रमाणम् आधारीकृत्य अस्माभिः तत्र अणमनूद्य रवरत्वं विधीयते इति मतं न स्वीक्रियते। इदानीम् एत्येतत्यूट्सु इति सूत्रम् अत्र कौमुद्याम् उच्यते पररूपगुणापवादः इति। उप एति उप एधते इति स्थिते वृद्धिरेचि इति सूत्रेण वृद्धौ प्राप्ताय तां बाधित्वा एङि पररूपम् इत्यनेन सूत्रेण पररूपं प्राप्नोति। तदपवादत्वेन इदं सूत्रं पुनरपि वृद्धिमेव विधत्ते। तथा च उपैति उपैधते इति सिद्ध्यति। एवं पृष्ठं वहति इत्यर्थे पृष्ठशब्दे उपपदे वह धातोः ण्विः प्रत्यये ततः द्वितीया बहुवचने शसि पृष्ठ वह ण्वि शस् इति स्थिते ण्वि प्रत्ययं निमित्तीकृत्य अत उपधायाः इति वृद्धिः पृष्ठवाह तत्र णिप्रत्ययस्य सर्वलोपित्वात् लोपः विकारस्य अनुबन्धत्वेन णकारस्य अनुबन्धत्वेन लोपः वकारस्य वेरवृक्तस्य इत्यपि लोपः। एवं पृष्ठवाह शस् इति स्थिते वाह ऊठ इति सूत्रेण वकारस्य सम्प्रसारणसंज्ञकः ऊडादेश ऊठ भवति आदेशः। एवञ्च पृष्ठ ऊह अस् इत्यवस्थायां पृष्ठ इत्यकारस्य ऊह इति ऊकारेण सह सन्धौ आद्गुणः इति सूत्रेण गुणे प्राप्ते तदपवादत्वेन अत्र ऊठग्रहणेन वृद्धिरुच्यते। अत्र प्रश्नः अवर्णात् एजाद्योः इण् एध् धात्वोः परयोः पूर्वपरस्थाने विहितः वृद्ध्यादेशः। तत्र परः इण् धातुः एध धातुश्च पूर्वः अवर्णः। तर्हि पूर्वपरयोः स्थाने विहितः वृद्ध्यादेशः अवर्ण इण् धातोः अवर्ण एध धातोः स्थाने खलु कर्तव्यः। तथा च सर्वादेशः कथं न भवति, इण् धातोः सर्वस्य एध धातोः सर्वस्य आदेशः कथं न भवति इति एकार इण् धातोः एध धातोश्च एकारस्यैव कथम् आदेशः भवति इति प्रश्नः। तत्र उत्तरम् इगोयणजि इति सूत्रात् अचीत्यनुवर्तते। एत्येतत्यूट्सु इत्यत्र सप्तमी वृक्षे शाखा इत्यत्र यथा सप्तमी तथा च एजादिषु एत्येतत्यूट्सु विद्यमानः यः अच् अवर्णात् तस्मिन् परे पूर्वपरयोः वृद्धिरेकादेशः स्यादिति निष्कृष्टः सूत्रार्थः। तथा च इदानीं पूर्वपरयोः इत्युक्ते अवर्ण एकारयोः इत्येव सम्भवति। स च एकारः इण् धातोः एध धातोश्च स्यात् इत्येव तत्र निर्बन्धः। प्रेदिधत् इति तत्र एजाद्योः एत्येतत्योः इति सूत्रवृत्तौ तत्र एजाद्योः इति विशेषणं दत्तं। तत्र एजादिग्रहणं इण् धातोः अपि विशेषणम् एध धातोरपि विशेषणं स्वीकृतं कौमुदीकारेण। तत्र प्रत्युदाहरणं किं तदभावे को दोषः इति चेत् यदा इण् धातुर्वा एध धातुर्वा एजादिः न भवति तदा अस्य सूत्रस्य प्रवृत्तिः मा भूत्। यथा मा भवान् प्रेदिधत् उपेतः इति। तत्र उपा इतः इत्यत्र इण् धातोः इकारादिरूपं तत्र उपेतः इति आद्गुणः इत्येव इष्यते।
प्रेदिधत् इत्यत्र एधधातोः इदम् असाधारणं रूपं यथा मा भवान् प्रेदिधत् अत्र माङि उपपदे प्रपूर्वकात् एधधातोः णिचि लुङि मा प्र एध णिच् चङ् लुङ् इति स्थिते मा प्र एधि चङ् त् इति जाते नौ चङ् उपधाया ह्रस्वः इति सूत्रेण एधि इत्यत्र ह्रस्वे उपधा ह्रस्वे कृते एध इत्यत्र ह्रस्वे कृते मा प्र इधि अ त् इति जाते अजादेर्द्वितीयस्य चङि इत्येवं द्वित्वे कृते मा प्र इदिधि अत् तत्र नेरनिडि इति सूत्रेण निलोपे मा प्र इदिध् अत् मा प्र इदिधत् इति जाते प्र इदिधत् इत्यत्र अवर्णात् इकारादिः एधधातुः विद्यते अत्र एत्येधत्यूट्सु इति सूत्रस्य प्रवृत्तिः माभूत् इत्येतदर्थम् एजादिग्रहणं तत्र एधतेरपि विशेषणं स्वीकृतं कौमुदीकृत अत्र नागेश कथयति मा भवान् प्रेदिधत् इत्यादिः प्रयोगः नास्त्येव यदि तादृशः प्रयोगः स्यात् तर्हि इणि इकारादौ प्रतिषेधः इति अत्र अस्मिन् सूत्रे वार्तिकं विद्यते तत्र इणुधातोरेव विषये प्रतिषेधः वार्तिककृता आरब्धः इणि इकारादौ प्रतिषेधः इति एधधातोर्विषये किमपि नोक्तम् यदि मा भवान् प्रेदिधत् इत्यादिः प्रयोगः अभविष्यत् तर्हि वार्तिककृता इणेधत्योरिकारादौ प्रतिषेधः इत्येव उक्तं स्यात् काशिकावृत्तावपि एज् ग्रहणम् एतेरेव विशेषणम् इति स्पष्टतया उक्तम् एत्येधत्योरेचि इति विशेषणमिति भाष्योक्तौ परन्तु भाष्ये एत्येधत्योरेचि इति विशेषणम् इति उक्तं विद्यते यद्यपि तत्र एत्येधत्योः एचि इति विशेषणम् इति तत्र एधतेः एचि इति कथं विशेषणम् इत्युक्ते व्यावर्तकविशेषणं नास्ति तत्तु उपरञ्जकविशेषणम् इति नागेशेन व्याख्यातम् एत्येधत्योरेचि इति विशेषणम् इति भाष्योक्तौ एधति विषये एजादिरिति उपरञ्जकविशेषणम् इति तत्र शेखरपङ्क्तिः उप एधयते इत्यत्र एत्येधत्यूट्सु इति सूत्रं प्रवर्तते वा एधयते इत्यादौ निजन्तत्वेन शब्दान्तरत्वं खलु एधधातुः एधतिः इति स्टिपानिर्देशे सति तत्र एधते इति केवलः एधधातुः खलु ग्राह्यः निजन्तस्य शब्दान्तरत्वं खलु इति प्रश्नः तत्र इदं समाधानम् अस्माभिः एत्येधत्योः एजाद्योः एत्येधत्योः अचिपरे इति अचि इत्यपि अनुवर्त्य व्याख्यातम् इणधातोः एधधातोश्च यः अच् तस्मिन् परे इत्यर्थः उक्तः एधयते इत्यत्र एधधातोः णिचि कृतेपि योऽयम् एकारः सः एधधातोरेव एधधातोर्न इति वक्तुं न शक्यते तस्मात् उप एधयते इत्यत्रापि अनेन सूत्रेण वृद्धिः भवत्येव इदानीं पुरस्तादपवादाः अनन्तरान् विधीन् बाधन्ते नोत्तरान् इति एकः न्यायः विद्यते तस्य न्यायस्य एतत् सूत्रसन्दर्भे उपन्यासः कृतः पुरस्तादपवादन्यायेन इयं वृद्धिः एङि पररूपम् इत्यस्यैव बाधिका न तु ओमाङोश्च इत्यस्य तेन अवैः इति वृद्धिरसाधुरेव इति कौमुदीस्थं वाक्यम् अवैः इत्यत्र अवैः इति वृद्धिरसाधुरेव इत्युक्ते अव आङ् इः इति स्थिते अव इत्युपसर्गः आङ् इत्युपसर्गः इः इति इणधातोः लोटि मध्यमपुरुषैकवचनं वचने रूपम् आङ् इः इत्यत्र एहि इति ओमाङ्गोश्च इत्यनेन आद्गुणः इति सूत्रेण एहि इति रूपं प्रथमं सम्पद्यते अव एहि इति जाते ओमाङ्गोश्च इत्यनेन पररूपे
अवेहि इति रूपम् इष्यते, पररूपमेव इष्यते। परन्तु अन्तादिवच्च इति न्यायेन एहि इत्यस्य त्वात् इण्धातुत्वाच्च तस्मिन् परे ओमाङोश्च इति पररूपं बाधित्वा एत्येतत्यूट्सु इत्यनेन वृद्धिः कथं न भवति इति प्रश्नः। तत्र उच्यते एत्येतत्यूट्सु इति अपवादः, सः पुरस्तादपवादो भवति। पूर्वमेव पठितः अयम् अपवादः। स्वबाध्यः उत्सर्गस्तु पश्चात् पठ्यते। सः उत्सर्गः कः, स्वबाध्यः उत्सर्गः कः इत्याकाङ्क्षायां प्रथमोपस्थितस्य एङि पररूपम् इत्यस्य लाभे सति तत् पररूपं बाधित्वैव अस्य सूत्रस्य आकाङ्क्षा निवृत्ता, बाधनाकाङ्क्षा निवृत्ता इति कृत्वा ततः पश्चात् पठितः उत्सर्गः न बाध्यते। तावता अस्य आकाङ्क्षा शान्ता। तथा च अव एहि इत्यवस्थायाम् एत्येतत्यूट्सु ओमाङोश्च इत्यनयोः प्राप्तयोः परत्वात् पररूपमेव प्रवर्तते इति सिद्धान्तः। इदानीम् ओमाङोश्च इति सूत्रम् एङि पररूपम् इत्यनन्तरमिदं सूत्रं पठ्यते। आद्गुणः इति सूत्रात् आद् इत्यनुवर्तते। अवर्णात् ओमि आङि च परे पूर्वपरयोः पररूपम् एकादेशः स्यात् इति सूत्रार्थः। अत्र विषयः पूर्वसूत्रात् एङि इत्यनुवर्तताम्। एङि पररूपम् इति सूत्रानन्तरं खलु इदं सूत्रं पठ्यते। एङि इत्यनुवर्तताम्। अवर्णात् परयोः एङाद्योः ओमाङोः पूर्वपरस्थाने पररूपैकादेशः स्यात् इति सूत्रार्थः अस्तु। एङि इत्यस्य अनुवर्तनार्थमेव अस्मिन् सूत्रे च इति प्रयुज्यते, ओमाङोश्च इति, अन्यथा चकारः व्यर्थः स्यात् इति कश्चन। अत्र उत्तरम् एङि इत्यस्य अनुवृत्तौ दोषः स्यात्। यथा शिव आ इहि इति स्थिते आ इहि इत्यत्र गुणे एकादेशे एहि इति जाते शिव एहि शिवेहि इत्येवं यत्र एकादेशेन एकादिः एङ् लभ्यते तत्रैव सूत्रप्रवृत्तिः। आ ऋषभः अर्षभः अद्य अर्षभः अद्यर्षभः इत्यादौ एङादित्व अभावे पररूपं न सिद्ध्येत्। अत्रापि आङ् विद्यते परन्तु एङादित्वं नास्ति। तस्मात् एङि इति नानुवर्तते लक्ष्यानुरोधात्। तर्हि चकारः किमर्थः इति चेत् व्यर्थः इत्येव सिद्धान्तः। अत्र कश्चन प्रश्नः, अद्य अर्षभः इति स्थिते ओमाङोश्च इति पररूपं परत्वात् बाधित्वा अकस्सवर्णे दीर्घः इति कथं न स्यात्, अद्यार्षभः इति कथं न स्यात् इति। ओमाङोश्च इति प्रतिपदविधिः, तस्मात् स एव दीर्घस्य बाधकः भविष्यति इति वक्तुं न शक्यते। कुतः प्रतिपदविधित्वमात्रेण तत्र बाधकत्वं न भवति। निरवकाशत्वम् अस्ति चेदेव प्रतिपदविधिरपि बाधते। ओमाङोश्च इति अन्यत्रापि तत्र निरवकाशत्वम् ओमाङोश्च इत्यस्य नास्ति। शिव एहि इत्यादौ तस्य सावकाशत्वात्। तथा हि मध्येपवादाः पूर्वान् विधीन् बाधन्ते नोत्तरान् इति न्यायेन ओमाङोश्च इत्येतत् शिव एहि इत्यादौ वृद्धिरेजि इति वृद्धिमेव बाधते, न तु अद्य अर्षभ इत्यादौ सवर्णदीर्घम्। ओमाङोश्च इति मध्येपवादः भवति। मध्येपवादाः पूर्वान् विधीन् बाधन्ते नोत्तरान् इति न्यायेन ओमाङोश्च इत्येतत् सूत्रं शिव एहि इत्यादौ वृद्धिरेजि इति वृद्धिमेव बाधते, न तु अद्य अर्षभ इत्यादौ सवर्णदीर्घम्। वृद्धिरेचि ओमाङोश्च अकसवर्णे दीर्घः इति त्रिषु तत्र मध्ये अपवादः ओमाङोश्च इत्येतत्। अस्य ओमाङोश्च इति मध्येपवादस्य मध्ये पठितस्य अपवादस्य उत्सर्गः भवितुं वृद्धिरेचि इत्यस्यापि योग्यता वर्तते,
अकस्सवर्णे दीर्घः इत्यस्यापि योग्यता विद्यते तर्हि कस्य बाधः भविष्यति इति चेत् मध्येपवादाः पूर्वान् विधीन् बाधन्ते नोत्तरान् पूर्वं विधिं बाधित्वा चरितार्थः मध्येपवादः उत्तरान् विधीन् न बाधन्ते इति तथा च अद्य अर्षभ इत्यादौ सवर्णदीर्घः एव कुतो न भवति इति प्रश्नः अत्र समाधानं यद्यपि मध्येपवादाः पूर्वान् विधीन् बाधन्ते नोत्तरान् इति न्यायः वर्तते ओमाङोश्च इति च मध्येपवादः भवितुमर्हति मध्ये पठितत्वात् परन्तु लक्ष्यानुरोधात् व्याकरणे तत्र द्विविधा चिन्ता भवति बाध्यविशेषचिन्ता बाध्यसामान्यचिन्ता इति तत्र लक्ष्यानुरोधादेव क्वचित् बाध्यसामान्यचिन्ता आश्रीयते क्वचित् बाध्यविशेषचिन्ता आश्रीयते यदा बाध्यविशेषचिन्ता भवति तदानीमेव पुरस्तादपवादाः अनन्तरान् विधीन् बाधन्ते नोत्तरान् मध्येपवादाः पूर्वान् विधीन् बाधन्ते नोत्तरान् इत्यादयः न्यायाः भवन्ति प्रकृते लक्ष्यम् अनुरुध्य बाध्यसामान्यचिन्ता अस्माभिराश्रीयते न तु बाध्यविशेषचिन्ता एवञ्च अत्र यथा पूर्वस्य बाधो भवति एवम् उत्तरस्यापि बाधः सिद्ध्यत्येव नाम सवर्णदीर्घमपि बाधित्वा ओमाङोश्च इत्येव प्रवर्तते इति बाध्यसामान्यचिन्तायां यद्यद् बाधितुं शक्यं तत्सर्वं बाध्यत एव बाध्यविशेष एके यत्किञ्चिदेकं बाधित्वा तत्र कृतार्थता न सम्भवति इति बाध्यसामान्यं सर्वं बाध्यते